रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमू रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। हरिः ओम्। अद्यारभ्य वयं संक्षेपरामायणं पठामः। संक्षेपरामायणं वाल्मीकिरामायणस्य बालकाण्डस्य प्रथमः सर्गः वर्तते। रामायणे सप्तकाण्डाः सन्ति। तत्र प्रथमः काण्डः बालकाण्डः। तस्य काण्डस्य प्रथमः सर्गः संक्षेपरामायणम् इत्युच्यते। अस्यैव बालरामायणं, मूलरामायणं, शतश्लोकी रामायणम् इत्यादि नामानि वर्तन्ते। अस्मिन् संक्षेपरामायणे रामायणस्य संक्षिप्ता कथा वर्तते। तत्र आदौ तपस्वी वाल्मीकिः अस्मिन् लोके कः गुणवान्, कः धैर्यवान्, कः पराक्रमी, कः तेजस्वी, कः धर्मज्ञः इत्यादि प्रश्नान् नारदं प्रति पृच्छति। तदा नारदः श्रीरामस्य वर्णनं कृत्वा तस्य कथां सर्वां वाल्मीकिं प्रति श्रावयति। अयं भागः संक्षेपरामायणम् इति प्रसिद्धः। अद्यारभ्य वयम् अस्य अध्ययनं कुर्मः। तत्र प्रथमः श्लोकः वर्तते। तपस्वाध्यायनिरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् इति। पुनरेकवारं पठामः। तपस्वाध्यायनिरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। तपस्वाध्यायनिरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिः मुनिपुङ्गवम्। श्लोकस्य अन्वयं पश्यामः। तपस्वी वाल्मीकिः तपस्वाध्यायनिरतं वाग्विदां वरं मुनिपुङ्गवं नारदं परिपप्रच्छ इति। अत्र परिपप्रच्छ इत्युक्तौ अपृच्छत् इत्यर्थः, नाम पृष्टवान्। कः पृष्टवान्? वाल्मीकिः पृष्टवान्। कीदृशः वाल्मीकिः पृष्टवान्? तपस्वी वाल्मीकिः पृष्टवान्। तपस्वी वाल्मीकिः कं पृष्टवान्? नारदं पृष्टवान्। कीदृशं नारदम् अपृच्छत्? मुनिपुङ्गवं नारदम् अपृच्छत्। पुनः कीदृशं मुनिपुङ्गवं नारदम् अपृच्छत्? वाग्विदां वरं मुनिपुङ्गवं नारदम् अपृच्छत्। पुनः कीदृशं वाग्विदां वरं मुनिपुङ्गवं नारदं पृष्टवान् इत्युक्तौ तपस्वाध्यायनिरतं वाग्विदां वरं मुनिपुङ्गवं नारदम् अपृच्छत्। तर्हि अस्य श्लोकस्य अर्थः कः इत्युक्तौ तपस्वी वाल्मीकिः सर्वदा तपसि तथा स्वाध्याये मग्नं शास्त्रज्ञेषु श्रेष्ठं मुनिश्रेष्ठं नारदमहर्षिम् अपृच्छत् इत्यर्थः। अयमेव अर्थः अत्र संस्कृतभाषायां दत्तमस्ति। एकवारं पठामः। तपस्वी महर्षिः वाल्मीकिः व्रतनियमादिषु वेदाध्ययनाध्यापनादिषु च सततं तत्परं ज्ञानिनां वरिष्ठं मुनिषु श्रेष्ठं देवर्षि नारदं पृष्टवान् इति। पुनः एकवारं पठामः। तपस्वी महर्षिः वाल्मीकिः व्रतनियमादिषु वेदाध्ययन अध्यापनादिषु च सततं तत्परं ज्ञानिनां वरिष्ठं मुनिषु श्रेष्ठं देवर्षि नारदं पृष्टवान् इति। श्लोके एकवारं विद्यमानानि
सर्वाणि पदानि पश्यामः। एकवारं पदपरिचयं वयं प्राप्नुमः। तपस्वी नकारान्त पुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनं। वाल्मीकिः इकारान्त पुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनं। तपस्वाध्यायनिरतम् अकारान्त पुल्लिङ्गशब्दः, द्वितीया विभक्तिः एकवचनं। वाग्विदां दकारान्त पुल्लिङ्गशब्दः, षष्ठी विभक्तिः बहुवचनं। वरम् अकारान्त पुल्लिङ्गशब्दः, द्वितीया विभक्तिः एकवचनं। मुनिपुङ्गवम् अकारान्त पुल्लिङ्गशब्दः, द्वितीया विभक्तिः एकवचनं। नारदम् अकारान्त पुल्लिङ्गशब्दः, द्वितीया विभक्तिः एकवचनं। परिपप्रच्छ इति क्रियापदं। परि इत्युपसर्गपूर्वक प्रच्छ धातोः लिट्लकार प्रथमपुरुष एकवचनरूपम्। अत्र इदानीं वाल्मीकिः इति प्रथमा विभक्ति एकवचने वर्तते, तर्हि अन्यत् पदं वर्तते प्रथमा विभक्ति एकवचने, तत् तस्य विशेषणं भवितुम् अर्हति। तर्हि तपस्वी वाल्मीकिः इति। नारदम् इत्यत्र द्वितीया विभक्तिः अस्ति, तर्हि द्वितीया विभक्तौ यद्यत् पदम् अस्ति तत् तस्य विशेषणं भवति। यथा इदानीं मुनिपुङ्गवम् इत्यस्ति, तर्हि नारदः मुनिपुङ्गवः, मुनिश्रेष्ठः इत्यर्थः। तथैव वाग्विदां वरम् इति द्वितीया विभक्तौ अस्ति, तर्हि तदपि नारदस्य विशेषणं, नाम पण्डितेषु श्रेष्ठः अयं तम् इति। अनन्तरं तपस्वाध्यायनिरतम् इत्यस्ति, तर्हि तपसि अध्ययने निरतः कः? नारदः इति। तपस्वाध्यायनिरतः, वाग्विदां वरः, मुनिपुङ्गवः नारदः। तं नारदं तपस्वी वाल्मीकिः पृष्टवान्। किमिति पृष्टवान्? अग्रिमं श्लोकं पठामः। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान्, धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः। पुनरेकवारं वदामः। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान्, धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः। कः नु अस्मिन् साम्प्रतं लोके गुणवान्, कः च वीर्यवान्, धर्मज्ञः च कृतज्ञः च सत्यवाक्यः दृढव्रतः। पुनरेकवारं वदामः। कः नु अस्मिन् साम्प्रतं लोके गुणवान्, कः च वीर्यवान्, धर्मज्ञः च कृतज्ञः च सत्यवाक्यः दृढव्रतः। साम्प्रतम् अस्मिन् लोके कः नु गुणवान्, कः च वीर्यवान्, कः धर्मज्ञः कृतज्ञः सत्यवाक्यः दृढव्रतः अस्ति इति वाल्मीकिः नारदं प्रति पृष्टवान्। साम्प्रतम् अस्मिन् लोके, इदानीम् अस्मिन् लोके कः गुणवान् अस्ति, कः उत्तमगुणयुक्तः वर्तते, कः वीर्यवान् अस्ति, नाम कः पराक्रमी अस्ति, कः धर्मज्ञः वर्तते, नाम धर्मशास्त्रवेत्ता, कः धर्मं जानाति, कः वर्तते, कः कृतज्ञः वर्तते, कृतम् उपकारं कः स्मरति, कृतं सर्वं यः जानाति, तादृशः कः अस्ति, सत्यवाक्यः, सर्वदा सत्यवक्ता कः अस्ति, अपि च दृढव्रतः कः अस्ति, नाम प्रतिज्ञां परिपालयति, तादृशः कः अस्ति, कृतं निश्चयं परिपालयति, तादृशः कः अस्ति इति वाल्मीकिः
नारदं प्रति परिपप्रच्छ पृष्टवान्। अत्र नु इत्यस्य खलु इत्यर्थः। अतः प्रश्नः एवं भवति, हे महर्षे, इदानीम् अस्मिन् जगति कः खलु विशिष्टगुणसम्पन्नः इति। अर्थम् एकवारं पठामः। हे महर्षे, इदानीम् अस्मिन् जगति कः खलु विशिष्टगुणसम्पन्नः, पराक्रमी, धर्मतत्त्ववेत्ता, परोपकारस्य अविस्मारकः, सततं सत्यवादी, दृढप्रतिज्ञश्च पुरुषः अस्ति। एवम् अग्रे, चारित्रेण च को युक्तः, सर्वभूतेषु को हितः, विद्वान् कः कः समर्थश्च, कश्चैकप्रियदर्शनः। चारित्रेण च को युक्तः, सर्वभूतेषु को हितः, विद्वान् कः कः समर्थश्च, कश्चैकप्रियदर्शनः। चारित्रेण च कः युक्तः, सर्वभूतेषु कः हितः, विद्वान् कः कः समर्थः, कः च एकप्रियदर्शनः। वाल्मीकिः एवं पृच्छन् अस्ति नारदं प्रति, चारित्रेण कः युक्तः, अर्थात् कः शीलसम्पन्नः, कः सच्चरित्रः, अनन्तरं सर्वभूतेषु को हितः, सर्वप्राणिनां हितचिन्तकः कः अस्ति, सर्वप्राणिनां हितं कः चिन्तयति, निखिलशास्त्रनिष्णातः कः वर्तते, सर्वकार्यसम्पादनपटुः समर्थः कः अस्ति, कः एकप्रियदर्शनः, अर्थात् एकवारं पश्यामः चेत् प्रियः भवेत्, तादृशः कः अस्ति इति वाल्मीकिः नारदं पृच्छति। अस्तु, अद्य वयं संक्षेपरामायणस्य प्रथमश्लोकत्रयं पठितवन्तः। अग्रिमकक्षायाम् अग्रिमश्लोकान् पठामः। तावत्पर्यन्तं भवन्तः तत्र विद्यमानं व्याख्यानं पठित्वा तत्र विद्यमानान् अभ्यासान् कुर्वन्तु। मिलामः। धन्यवादः।